नमो नमः भवतां सर्वेषां परिवेशिका कक्षायां स्वागतं करोमि। पुस्तकं व्याकरण कौमुदी प्रथमो भागः कनिष्ठ परिवेशिका प्रकरणम् अच संधि तत्र दीर्घ संधे उदाहरणानां रूप सिद्धि इत्यस्मिन् विषये अद्य वयं पठामः। तत्र देत्यारिः देत्य धन अरि इति अत्र अकः सवर्णे दीर्घः इति सूत्रेण पूर्व परयोः स्थाने आकार रूप सवर्ण दीर्घे एकादेशे कृते देत्यारि इति रूपं सिद्धम्। अग्रे श्रीसः श्रीधन ईसः इत्यत्र अक्कः सवर्णे दीर्घः इति सूत्रेण पूर्व परयोः स्थाने ईकार रूप सवर्ण दीर्घे एकादेशे कृते श्रीसः इति रूपं सिद्धम्। अग्रे विष्णुदयः विष्णुधन उदयः इति अत्र अकः सवर्णे इति सूत्रेण पूर्व परयोः स्थाने उकार रूप सवर्ण दीर्घे एकादेशे कृते विष्णुदयः इति रूपं सिद्धम्। अग्रे होत्रिकारः होत्रिधनरिकारः इत्यत्र अकः सवर्णे दीर्घः इति सूत्रेण पूर्व परयोः स्थाने ऋकार रूप सवर्णे दीर्घे एकादेशे कृते होत्रिकारः इति रूपं सिद्धम्। अथ वयं दीर्घसन्धि उदाहरणानि रूपसिद्धि कथं करणीयम् इति विषये पठितवन्तः। नमो नमः, धन्यवादः।